विश्वे सविपाहि विश्वम् त्वमीश्वरी देवी चराचरस्य हरिः ओम् गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वसो मम याहमजानि गर्वधमा त्वमजासि गर्वधम्मा ॐ अम्बे अम्बिके अम्बालिके नमानयति काश्चन स्वसत्यसखः सुभद्रिकां काम्बीलवासिनीम् ॐ तत्वायामि ब्रह्मणा वन्दमान सदा शास्त्रे यजमानो हविर्भिः अहेणमानो वरुणे हवोद्यं सगुं शमानयायुः प्रमुखैः ॐ समख्यै देव्या धिया सन् दक्षिणयो रुचर्षसा मामयायुः प्रमुखिर्मो अहं तव वीरं विधेय तव देवि सन्दृशि ॐ वसोः पवित्रमसि शतधारं वसोः पवित्रमसि सहस्रधारं वा देवत्वा सविता पुनातो वसोः पवित्रेण शतधारेण शुभा कामदुःखः ॐ भूर्भुवः स्वः गणेशाभिकाभ्यां नमः कलशा